मस्त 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 हो तुम ब्रह्मा भविष्य सी फ्लेयर इत्यादिकं तत्र चित्रेषु अस्तु अस्तु सत्यं कट् एवं कर्तुं अग्ने च किञ्चित् दूरं स्थापनं धूमस्य उपरोधः न भवति परन्तु अग्नेः तापात् अस्तु अस्तु चतुर्थिकः भवतः सूक्ष्मध्वनिं गृह्णाति वा यदि इदानीं भाषमाणो अस्ति तदत्र श्रोष्यते न जानाति इष्टे प्रारम्भे प्रणयनं भवति तद् प्रणीता प्रणयनम् इति मन्ये खलु प्रणय ओं प्रणय इति यद् अनुजानाति प्रणीता प्रणय एतत्तु अग्निनां प्रणयनं प्रणयनम् ब्रह्मणस्थानं कुत्र तत्र स्थापयतु आसन तं तु नोपविश एतावत् केवलं स्थानं स्थापय आसनं तत्र प्रेमा कहाँ गायब हो गया आवश्यकता नहीं पड़ेगी ओम ममाग्ने वर्चो विहवेश्वस्तु वयं त्वेन्धानास्तन्वं पुषेम मह्यन्नमन्तां प्रदिशश्चतस्रस्त्वयाध्यक्षेण प्रतनादयेम आघार काष्टौ अत्र ज़ूम आउट कथम अरे न आसते धन्यवाद ब्रह्माजी हाँ हे हे तिष्ठ किं वक्तव्यम् अधुना नैव किमपि ओ न वा तदानीम् अधुना तु केवलं वर्णनं भवति तत्र ब्रह्मासनं भवति खलु ओ तत्र आसनं नैव अस्तु अस्तु उपविश उपविश इतः तत्र गत्वा सर्वं तत्र एवम् अस्तु उपविश प्राङ्मुख उपविश श्रीवत्सगोत्रः सुप्रत्ययशर्मन् ओं भूपते महतो भूतस्य पते ब्रह्माणं त्वां वृणीमहे जगत्यै जगत्यरिष्टुभे अरिष्टु प्रजापतये
तत्र गमनसमये इदानीं तावदेव ॐ वाचस्पते यज्ञोपाय तत्र गन्तव्यं त्वं वाचस्पतिरसि त्वया यज्ञस्य रक्षा करणीया कस्मात् रक्षा करणीया दोषैः दोषेभ्यः ततः आगच्छ आसन्दितभिलाक एक दर्भ भी लाओ दर्भ निकालना है ना एक ही एक दर्भ हाँ आसंदी के नीचे एक दर्भ डाल देना हाँ तिष्ठ आगच्छतु नाम वदतु वा इदानीम् अहे दैधिषव्य इत्यादिकं वद आसनं दृष्ट्वा आसनं पश्य आदौ एकं गृहीत्वा निष्कासय आसनात् न उपरि दर्भः अस्ति खलु समीचीनम् नैवत्यां दिशि क्षिप निधान न निरस्तः पाप्मा तदभवत् निरस्तः पाप्मा सह तेन यं दुष्मः कुत्र क्षिपणीयम् इति वदति अत्र तिष्ठ ओके वा समीचीनम् इदानीं किं करोषि उपविश साधु यजमानावाचं यथा व्रतपते ब्रह्मचरिचामितच्छते यं तन्नमे राधिताम् यजमानस्तव पार्श्वे एव पश्यतु जलं नीतं खलु ताः एव प्रणीताः अहं चिन्तयामि मम स्थालिपाकेषु त्वामेव ब्रह्मणं करोमि इतः परं अवश्यं भवति सर्वेषु गृह्यहोमेषु प्रायेण ब्रह्म भवति एव तस्य स्थाने दर्भं स्थापयामि एतावत् इतः परं त्वां नियोजयामि परन्तु तत्र किं त्वया करणीयम् इत्येव न जानामि अस्तु ओं प्रणय इति वद यदा अहं प्रणयामि गृहकर्मसु अधिकानि कर्माणि न सन्ति हा
केवलं दक्षिणा स्वीकरणम् आम् अन्ते वरं ते ददामि ब्रह्मन् इति किमपि वरं दास्यामि तत्र पात्र वदिष्यति नाम महिलां पयोसि इति आज्यं निरूपति खलु तत् सः वदिष्यति आज्यपात्रम् एतत् इषेत्वा इति एवं स्थापयिष्यति ओ गार्हपति स्थापयति गमने एवमेव गमनीयम् एवं न गमनीयम् इति किमपि अवगतवान् वा इतस्तत्र गमने एवमेव गमनीयं न तु एवम् आगमनेपि एवमेव खलु केवलं यजमानः एवम् आगन्तुम् अर्हति अस्तु अस्तु होतर् तव नाम किं हरिमा स न वृत्तः अनन्तरं वरिष्यते अध्वर्युः वृतः वा वर्णं नास्ति अस्तु विशेषवर्णं केवलं ब्रह्मणः तथा सुप्रत्या अहं चिन्तयामि इदानीम् अस्तु षौषट् इत्यादिकं भविष्यति इति भवति खलु अस्तु षौषट् आश्रावय भवति नक्षत्रेष्टौ यदपि स्यावः तदेव तद् नास्ति अन्या इष्टिः एषा दर्शेष्टिः अपि च अन्या काचन इष्टिः तेन तया सह तन्त्रेण आगन्तुं भवताम् एवम् आगन्तुं शक्यते यतोहि यज्ञे नास्ति मध्यगमने प्रायश्चित्तं करणीयम् अवगतम् अस्तु श्रुतवान् वा आहवनीयगार्हपत्ययोर्मध्ये न चलनीयम् एवं परितः आगन्तव्यम् साधारण तव दूरवाण्यां पश्य किं तत् दूरवाणीं पश्य किं तत् न श्रूयते स्पष्टं वद न न न स्पष्टं वद यथा पुनः तथा न भवति तथा पश्य त्वं मूर्खसदृशम् अत्र धृतवान् तदा अग्रे आगच्छसि चेत् तद् बटन् नुद्यते आं तादृशं पार्श्वे स्यात् आम्
आधारद्वय विषये भवान् पृष्टवान् सूत्रं तु एवमेव अस्ति यज्ञशाला निर्माणार्थं अग्न्यागारे कुर्वन्ति तथा च अग्निहोत्र विधाने अपि तदानीम् एवम् आगच्छति यदा उदकधारायाः एवं क्षेपणं भवति खलु आवनीय कल्पते प्रति तदानीमपि आगच्छति आगारद्वयं तर्हि कथं सततम् उदकधारा गच्छेत् तदानीं चित्रकारः अपि वदति भाष्यकारः अपि सर्वेपि वदन्ति अस्य प्रयोजनात् तत्र आह्वनीयागारस्य इत्येव शब्दः आह्वनीयागारस्य पश्चिमद्वारं प्राप्तं गारपत्यागारस्य च पूर्वद्वारं प्राप्तम् एवमागच्छति अस्तु सर्वत्रैव आगारद्वयं भवितव्यम् इति बहुवारम् आगच्छति अहं मन्ये भवान् इतोपि एकम् उत्तरीं धरेत् पर्याप्तं वा अथवा आनेतुं वदामि यन्तां पञ्च ॐ अपहतं गुणरक्षः देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पोषणावस्थाभ्याम् अग्नये गृह्णामि अं देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पोषणावस्थाभ्याम् अग्नये गृह्णामि अं देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पोषणावस्थाभ्याम् अग्नये गृह्णामि ॐ देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पूष्णोऽस्ताभ्याम् इन्द्राग्निभ्यां गृह्णामि ॐ देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पूष्णोऽस्ताभ्याम् इन्द्राग्निभ्यां गृह्णामि इन्द्राग्निभ्यां दीर्घ ॐ देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पूष्णोऽस्ताभ्याम् इन्द्राग्निभ्यां गृह्णामि चरु के लिए भी अभी ग्रहण करना होगा भूलना चाहिए ॐ देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पूष्णोऽस्ताभ्याम् अदितये गृह्णामि ॐ देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पूष्णोऽस्ताभ्याम् अदितये गृह्णामि ॐ देवस्य त्वा सवितुः प्रसवेष्विनोर्बाभ्यां पूष्णोऽस्ताभ्याम् अदितये गृह्णामि भूताय त्वा नारातये परिशेषयामि ॐ सर्वविविक्येकम् ॐ दृग्वन्तान् दुर्जाः पृथिव्याम् ॐ गुर्वन्तर्क्षमन्वयमि ॐ पृथिव्यास्त्वा नाभौ साधयाम्यदित्या उपस्थे ज्ञेव्यज्ञो रक्ष पवित्रेस्थौ वैष्णव्यौ सवितृवः प्रसवौत्पनाम्यत्रेण पवित्रेण सूर्यस्य रश्मिभिः
ओं देवीरापो अग्रे गुवो अग्रे पुवो ग्र इम मध्यजन्यन्नयताग्रे जिज्ञपतिज्ञोषधातुं जिज्ञपतिं देवयुवं मधुक्मा इन्द्रो व्रणीत वृत्रतोर्जे जूयमिन्द्रमव्रणीत वृत्रतोर्जे ब्रह्मन् हविः प्रोक्षिष्यामि ओम अग्निष्टम प्रोक्षामि ओम इंद्राग्निभ्याम त्वादिष्टम प्रोक्षामि ओम अदितये त्वादिष्टम प्रोक्षामि अग्नेय पूर्ववत् पूर्ववत् मैंने जैसा पहले बताया वैसे पहले बताया है ना कौन सा बैटरी मध्ये एका रेखा अस्ति चेत् कियत् कालम् आगच्छेत्? करंट है? करंट है, देखो लाइट जलता है। नहीं, आज तुम अग्नि हो। अच्छा, ओम शर्मासी ओम अवधूतं रक्षो अवधूता आराधयः आदित्यास्त्वकसि प्रतितवादितुर्भेत्तु अद्विरसि वानस्पतिः प्रतितवादित्यास्त्वकभेत्तु ओम अग्नेस्तनुरसि वाचो विसर्जनं देव वीतये त्वा गृह्णामि चिरध्वर्यो मघवा आग्नीत हम
देवेभ्यो हवि समीक्षा ओम हविक्रदेहि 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 मोहित अहमेवं गतवान् इम्प्रेस्ड् इति कृतैव दोष इति अधुना एवं चिन्तितुं शक्यं वा कदाचित् तथा तु चिन्तितुं पुरा प्राश्चितः दीर्घो नास्ति खलु देवो वः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिद्रेण पाणिना देवो वः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिद्रेण पाणिना ओम दिखनासि पार्वते प्रत्यवा पर्वति वेतु धान्यमसि जिनसि देवान् ओम प्राणायत्वाभिनश्मि ध्यानायत्वाभिनश्मि ओम व्यानायत्वाभिनश्मि ओम दीर्घामनु प्रसितिमायुखे धान्देवो वः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिद्रेण पाणिना ओम चक्षुखेत्वा ईक्षे चित्रवाणी सदा तमन पदा भी परा द्रव्य सदा